नमस्कारः स्वागतमत्र भवतां सर्वेषां अस्मिन् संस्कृतवार्ता प्रसारणे अहमस्मि यशी भारद्वाज सम्प्रति अद्यतन वार्ताः अष्टानां वर्षाणाम् अन्तरालानन्तरम् ओलम्पिक क्रीडा महोत्सवे सहभागित्वस्य भारतीय हॉकी दलस्य स्वप्नः अन्ततो गत्वा साकारतां गतः विगतदिवसे ओलम्पिक अर्हतार्थम् आयोजितायाम् अन्त्यस्पर्धायाम् भारतीय दलेन फ्रांस देशीयं दलम् एकं विरुद्ध अष्टभिः गोलकैः पराजित्य उल्लेखनीयो विजयोऽधिगतः द्वन्द्वेऽस्मिन् क्रीडकेन संदीप सिंहेन आहत्य षोडश गोलकानि समर्जितानि देशत्रयाणाम् एकदिवसीय क्रिकेट श्रृंखलायां सिडनी नगरे सम्पन्ने द्वन्द्वे ऑस्ट्रेलिया देशेन भारतीय दलं 87 धावनांकैः पराजितम् एतेन ऑस्ट्रेलिया दलेन स्थापितस्य 53-100 लक्ष्यम् अनुश्रियते स्म श्रृंखलायाम् अस्यां सततं भारतस्य तृतीयोऽयं पराजयो वर्तते निर्वाचनायोगेन रविवासरे प्रोक्तं यत् लखनऊनगरे एकस्मिन् सुरक्षित भाण्डागारे निक्षिप्तानि ईवीएम इत्याख्यानि मतदान पञ्जीकारकाणि उपकरणानि तत्र जलक्षरणात् न कथङ्कारमपि क्षतिग्रस्तान्यभूवन् पर्यवेक्षकद्वयेन सरोजनीनगर महिपालगंज इति विधानसभा क्षेत्रद्वयस्य मतदान पञ्जीकरणानाम् उपकरणानां सूक्ष्मान्वेक्षणं विधाय एतद् उद्घोषितम् उत्तर प्रदेश विधानसभाया षष्ठचरणीय छन्दाकलनार्थं नैर्वाचनिक प्रचाराभियानं विगतसायं सम्पन्नताम् अगात् राज्यस्य दक्षिण दिग् विभागे त्रयोदश जनपदेषु 68 संख्याकानां स्थानानां कृते छन्दाकलनं श्वः विधास्यते एतच्चरणान्तर्गतं प्रायशः 17,00,000,2 मतदातारः 3,11,00,000 संख्याकानां प्रत्याशिनां भाग्यनिर्णयं विधास्यन्ति उत्तर प्रदेशस्य लखीमपुर खीरी जनपदे स्वास्थ्य विभागे कार्यरतस्य लेखाकारस्य महेन्द्र कुमार शर्मणः मृत्युहेतुः केन्द्रीय अन्वीक्षण विभाग द्वारा अन्वीक्षणार्थम् उत्तर प्रदेश प्रशासनेन अनुशंसितम् एतन्मासस्य सप्तम दिवसात् विलुप्तिम् गतस्य तस्य पार्थिवम् वपुः प्रवर्तमान मासस्य पञ्चम दिवसे सम्प्राप्तम् आसीत् एनआरएचएम इति राष्ट्रीय ग्रामीण स्वास्थ्य योजना अन्तर्गतम् प्रदत्त केन्द्रीय धनराशौ 10,000,00,000,000 तथोक्तरूपेण अनैम्यम् आक्षिप्यते काण्डेऽस्मिन् पञ्चमीयम् जनहानिः सूच्यते विद्रोहिणा प्रति सुरक्षा सैनिकैः सम्पादित गोलिकावर्षण मध्ये सीरिया देशे विगतदिवसे नूतन संविधानं लक्ष्यीकृत्य जनमत संग्रह सम्पादितः विरोधिदलैः अस्य बहिष्कारो विहितः ते राष्ट्रपतेः बशर अल असद इत्यस्य पदादपसारणं वाञ्छन्ति सूचनाभिर्ज्ञायते यत् मध्य दमिश्क नगरे प्रभूतमात्रिकः लोकः जनमत संग्रहे सहभागित्वं निरवहन् परम् उपनगरेषु अयम् अल्पगतिक एव आसीत् सैन्यबलानां हिंस्राभियाने 34 जनानां प्राणहानिरपि सूचिता अत्रान्तरे अमेरिका सहिते पाश्चात्यदेशे जनमत संग्रहोऽयं प्रवञ्चनारूपेण उद्घोषितः अफगानिस्तानदेशे नाटो संघटनस्य वरिष्ठाधिकारिद्वयस्य हत्यानन्तरं साम्प्रतं फ्रांस जर्मनी देशाभ्यामपि तद्देशात् स्वीय कूटनीतिज्ञः दूरीक्रियन्ते अफगानिस्तानदेशे अमेरिकीय सैन्यसदस्यैः कुरान इति पवित्रग्रन्थस्य दाहकाण्डानन्तरं हिंस्रविरोध प्रदर्शनानि अनुष्ठितानि येषु विगत कतिपय दिवसेषु 30+ जनाः निहताः बहुप्रतीक्षानन्तरं सिने दर्शकानां कृते अन्ततः ऑस्कर दिवसः समागतः 84वें अस्मिन् ऑस्कर एकेडमी अलंकरण महोत्सवे श्वेतकृष्ण वर्णजनानां जीवनाधारित विषये मूक चलचित्रमपि प्रतिस्पर्धासु अस्ति एतदर्थं नामांकितेषु चलचित्रेषु द आर्टिस्ट द हेल्प हुगो मनीबॉल वॉर हॉर्स मिडनाइट इन पेरिस इत्यादीनि उल्लेखनीयानि सन्ति अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत् श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः शुभमस्तु तावत्